सन्तानप्राप्तिकी ऋणविमुक्तिकी ज्ञानसिद्धिकी श्री सुब्रह्मण्येश्वर अष्टोत्तरशतनामावली सुब्रह्मण्यं सुब्रह्मण्यं षण्मुखनाद सुब्रह्मण्यं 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 शङ्करपुत्र सुब्रह्मण्यं ॐ श्रीसुब्रह्मण्य अष्टोत्तर सतनामावली ॐ स्कन्दाय नमः ॐ गुहाय नमः ॐ ॐमुखाय नमः ॐ ॐलनेत्रसुताय नमः ॐ प्रभवे नमः ॐ पिङ्गलाय नमः ॐ कृत्तिकासूनवे नमः ॐ सिकिवाहाय नमः ॐ द्विषड्भुजाय नमः ॐ द्विषन्नेत्राय नमः ॐ शक्तिधराय नमः ॐ पिसितास्य प्रभञ्जनाय नमः ॐ तारकासुरसंहारिणे नमः ॐ रक्षोबलविमर्दनाय नमः ॐ मत्ताय नमः ॐ प्रमत्ताय नमः ॐ उन्मत्ताय नमः वों सुरसैन्यसुरक्षकाय नमः ॐ देवसेनापतये नमः ॐ प्राज्ञाय नमः ॐ कृपालवे नमः ॐ भक्तवत्सलाय नमः ॐ उमासुताय नमः ॐ शक्तिधराय नमः ॐ कुमाराय नमः ॐ क्रौञ्चधारणाय नमः ॐ न्यै नमः ॐ अग्निजन्मने नमः ॐ विशाखाय नमः ॐ शङ्करात्मजाय नमः ॐ शिवस्वामिने नमः ॐ गुणस्वामिने नमः ॐ सर्वस्वामिने नमः ॐ सनातनाय नमः ॐ अनन्तशक्तये नमः ॐ अक्षोभ्याय नमः ॐ पार्वतीप्रियनन्दनाय नमः ॐ गङ्गासुताय नमः ॐ शरोद्भूताय नमः ॐ आहूताय नमः ॐ पावकात्मजाय नमः ॐ जृम्बाय नमः ॐ प्रजृम्बाय नमः ॐ विजृम्बाय नमः ं कमलासनसंस्तुताय नमः ओं एकवर्णाय नमः ओं द्विवर्णाय नमः ओं त्रिवर्णाय नमः ॐ सुमनोहराय नमः ओं चतुर्वर्णाय नमः ॐ पञ्चवर्णाय नमः ॐ प्रजापतये नमः ओं अहर्पतये नमः ॐ अग्निगर्भाय नमः ॐ समीगर्भाय नमः ॐ विश्वरेतसे नमः ॐ सुरारिघ्ने नमः ॐ हरिद्वर्णाय नमः ॐ शुभकराय नमः ॐ वटवे नमः ॐ वटुवेषभृते नमः ॐ पूष्णे नमः ॐ गभस्तये नमः ॐ गहनाय नमः ॐ चन्द्रवर्णाय नमः ॐ कलाधराय नमः ॐ मायाधराय नमः ॐ महामायिने नमः ॐ कैवल्याय नमः ॐ ॐ शङ्करात्मजाय नमः ॐ विश्वयोनये नमः ॐ ॐ अमेयात्मने नमः ॐ तेजोनिदये नमः ॐ अनामयाय नमः ॐ परमेष्ठिने नमः ॐ परब्रह्मणे नमः ॐ वेदगर्भाय नमः ॐ विराट्सुताय नमः ॐ पुलिन्दकन्याभद्रे नमः ॐ महासारस्वतावृताय नमः ॐ आश्रिताखिलदात्रे नमः ओं चोरज्ञाय नमः वो रोगनाशनाय नमः ओं अनन्तमूर्तये नमः वों आनन्दाय नमः वों शिखण्डीकृतकेतनाय नमः वों डम्बाय नमः ओं परमडम्बाय नमः वों महाडम्बाय नमः वो वृषाकपये नमः ं कारणोपात्तदेहाय नमः ओं कारणातीतविग्रहाय नमः ॐ अनीश्वराय नमः ॐ अमृताय नमः ॐ प्राणाय नमः ॐ प्राणायामपरायणाय नमः ॐ विरुद्धहन्त्रे नमः ॐ विरग्नाय नमः ॐ रक्तश्यामगलाय नमः ॐ सुब्रह्मण्याय नमः ॐ गुहाय नमः ॐ प्रीताय नमः ॐ ब्रह्मण्याय नमः ॐ ब्राह्मणप्रियाय नमः ॐ वंशवृद्धिकराय नमः ॐ वेदाय नमः ॐ वेद्याय नमः ॐ अक्षयफलप्रदाय नमः